श्रीपरशुरामस्तोत्रम्। कराभ्यां परशुं चापं दधानं रेणुकात्मजं जामदग्न्यं भजे रामं भार्गवं क्षत्रियान्तकम्। नमामि भार्गवं रामं रेणुकाचित्तनन्दनं मोचितं वार्तिमुत्पात नाशनं क्षत्रनाशनं भयार्तस्वजनत्राड तत्परं धर्मतत्परं गतगर्वप्रियं शूरं जमदग्निसुतं मतं वशीकृतमहादेवं दृप्तभूपकुलान्तकं तेजस्विनं कार्तवीर्यं नाशनं भवनाशनं परशुं दक्षिणे हस्ते वामे च दधतं धुनः रम्यं भृगुकुलोत्तंसं घनश्यामं मनोहरं शुद्धं बुद्धं महाप्रज्ञा पण्डितं रणपण्डितं रामं श्रीदत्तकरुणा भाजनं विप्ररञ्जनं मार्गडाशोषितान्ध्यंशं पावनं चिरजीविनं य एतानि जपेद्राम नामानि सकृती भवेत्। कराभ्यां परशुं चापं दधानं रेणुकात्मजं जामदग्न्यं भजे रामं भार्गवं क्षत्रियान्तकम्। नमामि भार्गवं रामं रेणुकाचित्तनन्दनं मोचितं वार्तिमुत्पात नाशनं क्षत्रनाशनं भयार्तस्वजनत्राड तत्परं धर्मतत्परं गतगर्वप्रियं शूरं जमदग्निसुतं मतं वशीकृतमहादेवं दृप्तभूपकुलान्तकं तेजस्विनं कार्तवीर्यं नाशनं भवनाशनं परशुं दक्षिणे हस्ते वामे च दधतं धुनः रम्यं भृगुकुलोत्तंसं घनश्यामं मनोहरं शुद्धं बुद्धं महाप्रज्ञा पण्डितं रणपण्डितं रामं श्रीदत्तकरुणा भाजनं विप्ररञ्जनं मार्गडाशोषितान्ध्यंशं पावनं चिरजीविनं य एतानि जपेद्राम नामानि सकृती भवेत्। कराभ्यां परशुं चापं दधानं रेणुकात्मजं जामदग्न्यं भजे रामं भार्गवं क्षत्रियान्तकम्। नमामि भार्गवं रामं रेणुकाचित्तनन्दनं मोचितं वार्तिमुत्पात नाशनं क्षत्रनाशनं भयार्तस्वजनत्राड तत्परं धर्मतत्परं गतगर्वप्रियं शूरं जमदग्निसुतं मतं वशीकृतमहादेवं दृप्तभूपकुलान्तकं तेजस्विनं कार्तवीर्यं नाशनं भवनाशनं परशुं दक्षिणे हस्ते वामे च दधतं धुनः रम्यं भृगुकुलोत्तंसं घनश्यामं मनोहरं शुद्धं बुद्धं महाप्रज्ञा पण्डितं रणपण्डितं रामं श्रीदत्तकरुणा भाजनं विप्ररञ्जनं मार्गडाशोषितान्ध्यंशं पावनं चिरजीविनं य एतानि जपेद्राम नामानि सकृती भवेत्। कराभ्यां परशुं चापं दधानं रेणुकात्मजं जामदग्न्यं भजे रामं भार्गवं क्षत्रियान्तकम्। नमामि भार्गवं रामं रेणुकाचित्तनन्दनं मोचितं वार्तिमुत्पात नाशनं क्षत्रनाशनं भयार्तस्वजनत्राड। तत्परं धर्मतत्परं गतगर्वप्रियं शूरं जमदग्निसुतं मतं वशीकृतमहादेवं दृप्तभूपकुलान्तकं तेजस्विनं कार्तवीर्यं नाशनं भवनाशनं परशुं दक्षिणे हस्ते वामे च दधतं धुनः रम्यं भृगुकुलोत्तंसं घनश्यामं मनोहरं शुद्धं बुद्धं महाप्रज्ञा पण्डितं रडपण्डितं रामं श्रीदत्तकरुणा भाजनं विप्ररञ्जनं मार्गडाशोषितान्ध्यंशं पावनं चिरजीविनं य एतानि जपेद्राम नामानि सकृती भवेत्। कराभ्यां परशुं चापं दधानं रेणुकात्मजं जामदग्न्यं भजे रामं भार्गवं क्षत्रियान्तकं नमामि भार्गवं रामं रेणुकाचित्तनन्दनं मोचितं वार्तिमुत्पात नाशनं क्षत्रनाशनं भयार्तस्वजनत्राड तत्परं धर्मतत्परं गतगर्वप्रियं शूरं जमदग्निसुतं मतं वशीकृतमहादेवं दृप्तभूपकुलान्तकं तेजस्विनं कार्तवीर्यं नाशनं भवनाशनं परशुं दक्षिणे हस्ते वामे च दधतं धुनः रम्यं भृगुकुलोत्तंसं घनश्यामं मनोहरं शुद्धं बुद्धं महाप्रज्ञा पण्डितं रडपण्डितं रामं श्रीदत्तकरुणा भाजनं विप्ररञ्जनं मार्गडाशोषितान्ध्यंशं पावनं चिरजीविनं य एतानि जपेद्राम नामानि सकृती भवेत्। कराभ्यां परशुं चापं दधानं रेणुकात्मजं जामदग्न्यं भजे रामं भार्गवं क्षत्रियान्तकं नमामि भार्गवं रामं रेणुकाचित्तनन्दनं मोचितं वार्तिमुत्पात नाशनं क्षत्रनाशनं भयार्तस्वजनत्राड तत्परं धर्मतत्परं गतगर्वप्रियं शूरं जमदग्निसुतं मतं वशीकृतमहादेवं दृप्तभूपकुलान्तकं तेजस्विनं कार्तवीर्यं नाशनं भवनाशनं परशुं दक्षिणे हस्ते वामे च दधतं धुनः रम्यं भृगुकुलोत्तंसं घनश्यामं मनोहरं शुद्धं बुद्धं महाप्रज्ञा पण्डितं रडपण्डितं रामं श्रीदत्तकरुणा भाजनं विप्ररञ्जनं मार्गडाशोषितान्ध्यंशं पावनं चिरजीविनं य एतानि जपेद्राम नामानि सकृती भवेत्। कराभ्यां परशुं चापं दधानं रेणुकात्मजं जामदग्न्यं भजे रामं भार्गवं क्षत्रियान्तकं नमामि भार्गवं रामं रेणुकाचित्तनन्दनं मोचितं वार्तिमुत्पात नाशनं क्षत्रनाशनं भयार्तस्वजनत्राड तत्परं धर्मतत्परं गतगर्वप्रियं शूरं जमदग्निसुतं मतं वशीकृतमहादेवं दृप्तभूपकुलान्तकं तेजस्विनं कार्तवीर्यं नाशनं भवनाशनं परशुं दक्षिणे हस्ते वामे च दधतं धुनः रम्यं भृगुकुलोत्तंसं। घनश्यामं मनोहरं शुद्धं बुद्धं महाप्रज्ञा पण्डितं रडपण्डितं रामं श्रीदत्तकरुणा भाजनं विप्ररञ्जनं मार्गडाशोषितान्ध्यंशं पावनं चिरजीविनं य एतानि जपेद्राम नामानि सकृती भवेत्। कराभ्यां परशुं चापं दधानं रेणुकात्मजं जामदग्न्यं भजे रामं भार्गवं क्षत्रियान्तकं नमामि भार्गवं रामं रेणुकाचित्तनन्दनं मोचितं वार्तिमुत्पात नाशनं क्षत्रनाशनं भयार्तस्वजनत्राड तत्परं धर्मतत्परं गतगर्वप्रियं शूरं जमदग्निसुतं मतं वशीकृतमहादेवं दृप्तभूपकुलान्तकं तेजस्विनं कार्तवीर्यं नाशनं भवनाशनं परशुं दक्षिणे हस्ते वामे च दधतं धुनः रम्यं भृगुकुलोत्तंसं घनश्यामं मनोहरं शुद्धं बुद्धं महाप्रज्ञा पण्डितं रडपण्डितं रामं श्रीदत्तकरुणा भाजनं विप्ररञ्जनं मार्गडाशोषितान्ध्यंशं पावनं चिरजीविनं य एतानि जपेद्राम नामानि सकृती भवेत्। कराभ्यां परशुं चापं दधानं रेणुकात्मजं जामदग्न्यं भजे रामं भार्गवं क्षत्रियान्तकं नमामि भार्गवं रामं रेणुकाचित्तनन्दनं मोचितं वार्तिमुत्पात नाशनं क्षत्रनाशनं भयार्तस्वजनत्राड तत्परं धर्मतत्परं गतगर्वप्रियं शूरं जमदग्निसुतं मतं वशीकृतमहादेवं दृप्तभूपकुलान्तकं तेजस्विनं कार्तवीर्यं नाशनं भवनाशनं परशुं दक्षिणे हस्ते वामे च दधतं धुनः रम्यं भृगुकुलोत्तंसं घनश्यामं मनोहरं शुद्धं बुद्धं महाप्रज्ञा पण्डितं रडपण्डितं रामं श्रीदत्तकरुणा भाजनं विप्ररञ्जनं मार्गडाशोषितान्ध्यंशं पावनं चिरजीविनं य एतानि जपेद्राम नामानि सकृती भवेत्। कराभ्यां परशुं चापं दधानं रेणुकात्मजं जामदग्न्यं भजे रामं भार्गवं क्षत्रियान्तकं नमामि भार्गवं रामं रेणुकाचित्तनन्दनं मोचितं वार्तिमुत्पात नाशनं क्षत्रनाशनं भयार्तस्वजनत्राड तत्परं धर्मतत्परं गतगर्वप्रियं शूरं जमदग्निसुतं मतं वशीकृतमहादेवं दृप्तभूपकुलान्तकं तेजस्विनं कार्तवीर्यं नाशनं भवनाशनं परशुं दक्षिणे हस्ते वामे च दधतं धुनः रम्यं भृगुकुलोत्तंसं घनश्यामं मनोहरं शुद्धं बुद्धं महाप्रज्ञा पण्डितं रडपण्डितं रामं श्रीदत्तकरुणा भाजनं विप्ररञ्जनं मार्गडाशोषितान्ध्यंशं पावनं चिरजीविनं य एतानि जपेद्राम नामानि सकृती भवेत्। कराभ्यां परशुं चापं दधानं रेणुकात्मजं जामदग्न्यं भजे रामं भार्गवं क्षत्रियान्तकं। नमामि भार्गवं रामं रेणुकाचित्तनन्दनं मोचितं वार्तिमुत्पात नाशनं क्षत्रनाशनं भयार्तस्वजनत्राड तत्परं धर्मतत्परं गतगर्वप्रियं शूरं जमदग्निसुतं मतं वशीकृतमहादेवं दृप्तभूपकुलान्तकं तेजस्विनं कार्तवीर्यं नाशनं भवनाशनं परशुं दक्षिणे हस्ते वामे च दधतं धुनः रम्यं भृगुकुलोत्तंसं घनश्यामं मनोहरं शुद्धं बुद्धं महाप्रज्ञा पण्डितं रणपण्डितं रामं श्रीदत्तकरुणा भाजनं विप्ररञ्जनं मार्गडाशोषितान्ध्यंशं पावनं चिरजीविनं य एतानि जपेद्राम नामानि सकृती भवेत्। कराभ्यां परशुं चापं दधानं रेणुकात्मजं जामदग्न्यं भजे रामं भार्गवं क्षत्रियान्तकं। नमामि भार्गवं रामं रेणुकाचित्तनन्दनं मोचितं वार्तिमुत्पात नाशनं क्षत्रनाशनं भयार्तस्वजनत्राड तत्परं धर्मतत्परं गतगर्वप्रियं शूरं जमदग्निसुतं मतं वशीकृतमहादेवं दृप्तभूपकुलान्तकं तेजस्विनं कार्तवीर्यं नाशनं भवनाशनं परशुं दक्षिणे हस्ते वामे च दधतं धुनः रम्यं भृगुकुलोत्तंसं घनश्यामं मनोहरं शुद्धं बुद्धं महाप्रज्ञा पण्डितं रणपण्डितं रामं श्रीदत्तकरुणा भाजनं विप्ररञ्जनं मार्गडाशोषितान्ध्यंशं पावनं चिरजीविनं य एतानि जपेद्राम नामानि सकृती भवेत्। कराभ्यां परशुं चापं दधानं रेणुकात्मजं जामदग्न्यं भजे रामं भार्गवं क्षत्रियान्तकं। नमामि भार्गवं रामं रेणुकाचित्तनन्दनं मोचितं वार्तिमुत्पात नाशनं क्षत्रनाशनं भयार्तस्वजनत्राड तत्परं धर्मतत्परं गतगर्वप्रियं शूरं जमदग्निसुतं मतं वशीकृतमहादेवं दृप्तभूपकुलान्तकं तेजस्विनं कार्तवीर्यं नाशनं भवनाशनं परशुं दक्षिणे हस्ते वामे च दधतं धुनः रम्यं भृगुकुलोत्तंसं घनश्यामं मनोहरं शुद्धं बुद्धं महाप्रज्ञा पण्डितं रणपण्डितं रामं श्रीदत्तकरुणा भाजनं विप्ररञ्जनं मार्गडाशोषितान्ध्यंशं पावनं चिरजीविनं य एतानि जपेद्राम नामानि सकृती भवेत्। कराभ्यां परशुं चापं दधानं रेणुकात्मजं जामदग्न्यं भजे रामं भार्गवं क्षत्रियान्तकं। नमामि भार्गवं रामं रेणुकाचित्तनन्दनं मोचितं वार्तिमुत्पात नाशनं क्षत्रनाशनं भयार्तस्वजनत्राड तत्परं धर्मतत्परं गतगर्वप्रियं शूरं। जमदग्निसुतं मतं वशीकृतमहादेवं दृप्तभूपकुलान्तकं तेजस्विनं कार्तवीर्यं नाशनं भवनाशनं परशुं दक्षिणे हस्ते वामे च दधतं धुनः रम्यं भृगुकुलोत्तंसं घनश्यामं मनोहरं शुद्धं बुद्धं महाप्रज्ञा पण्डितं रडपण्डितं रामं श्रीदत्तकरुणा भाजनं विप्ररञ्जनं मार्गडाशोषितान्ध्यंशं पावनं चिरजीविनं य एतानि जपेद्राम नामानि सकृती भवेत्। कराभ्यां परशुं चापं दधानं रेणुकात्मजं जामदग्न्यं भजे रामं भार्गवं क्षत्रियान्तकं नमामि भार्गवं रामं रेणुकाचित्तनन्दनं मोचितं वार्तिमुत्पात नाशनं क्षत्रनाशनं भयार्तस्वजनत्राड तत्परं धर्मतत्परं गतगर्वप्रियं शूरं जमदग्निसुतं मतं वशीकृतमहादेवं दृप्तभूपकुलान्तकं तेजस्विनं कार्तवीर्यं नाशनं भवनाशनं परशुं दक्षिणे हस्ते वामे च दधतं धुनः रम्यं भृगुकुलोत्तंसं घनश्यामं मनोहरं शुद्धं बुद्धं महाप्रज्ञा पण्डितं रडपण्डितं रामं श्रीदत्तकरुणा भाजनं विप्ररञ्जनं मार्गडाशोषितान्ध्यंशं पावनं चिरजीविनं य एतानि जपेद्राम नामानि सकृती भवेत्। कराभ्यां परशुं चापं दधानं रेणुकात्मजं जामदग्न्यं भजे रामं भार्गवं क्षत्रियान्तकं नमामि भार्गवं रामं रेणुकाचित्तनन्दनं मोचितं वार्तिमुत्पात नाशनं क्षत्रनाशनं भयार्तस्वजनत्राड तत्परं धर्मतत्परं गतगर्वप्रियं शूरं जमदग्निसुतं मतं वशीकृतमहादेवं दृप्तभूपकुलान्तकं तेजस्विनं कार्तवीर्यं नाशनं भवनाशनं परशुं दक्षिणे हस्ते वामे च दधतं धुनः रम्यं भृगुकुलोत्तंसं घनश्यामं मनोहरं शुद्धं बुद्धं महाप्रज्ञा पण्डितं रडपण्डितं रामं श्रीदत्तकरुणा भाजनं विप्ररञ्जनं मार्गडाशोषितान्ध्यंशं पावनं चिरजीविनं य एतानि जपेद्राम नामानि सकृती भवेत्। कराभ्यां परशुं चापं दधानं रेणुकात्मजं जामदग्न्यं भजे रामं भार्गवं क्षत्रियान्तकं नमामि भार्गवं रामं रेणुकाचित्तनन्दनं मोचितं वार्तिमुत्पात नाशनं क्षत्रनाशनं भयार्तस्वजनत्राड तत्परं धर्मतत्परं गतगर्वप्रियं शूरं जमदग्निसुतं मतं वशीकृतमहादेवं दृप्तभूपकुलान्तकं तेजस्विनं कार्तवीर्यं नाशनं भवनाशनं परशुं दक्षिणे हस्ते वामे च दधतं धुनः रम्यं भृगुकुलोत्तंसं घनश्यामं मनोहरं शुद्धं बुद्धं महाप्रज्ञा। पण्डितं रडपण्डितं रामं श्रीदत्तकरुणा भाजनं विप्ररञ्जनं मार्गडाशोषितान्ध्यंशं पावनं चिरजीविनं य एतानि जपेद्राम नामानि सकृती भवेत्। कराभ्यां परशुं चापं दधानं रेणुकात्मजं जामदग्न्यं भजे रामं भार्गवं क्षत्रियान्तकं नमामि भार्गवं रामं रेणुकाचित्तनन्दनं मोचितं वार्तिमुत्पात नाशनं क्षत्रनाशनं भयार्तस्वजनत्राड तत्परं धर्मतत्परं गतगर्वप्रियं शूरं जमदग्निसुतं मतं वशीकृतमहादेवं दृप्तभूपकुलान्तकं तेजस्विनं कार्तवीर्यं नाशनं भवनाशनं परशुं दक्षिणे हस्ते वामे च दधतं धुनः रम्यं भृगुकुलोत्तंसं घनश्यामं मनोहरं शुद्धं बुद्धं महाप्रज्ञा पण्डितं रडपण्डितं रामं श्रीदत्तकरुणा भाजनं विप्ररञ्जनं मार्गडाशोषितान्ध्यंशं पावनं चिरजीविनं य एतानि जपेद्राम नामानि सकृती भवेत्। कराभ्यां परशुं चापं दधानं रेणुकात्मजं जामदग्न्यं भजे रामं भार्गवं क्षत्रियान्तकं नमामि भार्गवं रामं रेणुकाचित्तनन्दनं मोचितं वार्तिमुत्पात नाशनं क्षत्रनाशनं भयार्तस्वजनत्राड तत्परं धर्मतत्परं गतगर्वप्रियं शूरं जमदग्निसुतं मतं वशीकृतमहादेवं दृप्तभूपकुलान्तकं तेजस्विनं कार्तवीर्यं नाशनं भवनाशनं परशुं दक्षिणे हस्ते वामे च दधतं धुनः रम्यं भृगुकुलोत्तंसं घनश्यामं मनोहरं शुद्धं बुद्धं महाप्रज्ञा पण्डितं रडपण्डितं रामं श्रीदत्तकरुणा भाजनं विप्ररञ्जनं मार्गडाशोषितान्ध्यंशं पावनं चिरजीविनं य एतानि जपेद्राम नामानि सकृती भवेत्। कराभ्यां परशुं चापं दधानं रेणुकात्मजं जामदग्न्यं भजे रामं भार्गवं क्षत्रियान्तकं नमामि भार्गवं रामं रेणुकाचित्तनन्दनं मोचितं वार्तिमुत्पात नाशनं क्षत्रनाशनं भयार्तस्वजनत्राड तत्परं धर्मतत्परं गतगर्वप्रियं शूरं जमदग्निसुतं मतं वशीकृतमहादेवं दृप्तभूपकुलान्तकं तेजस्विनं कार्तवीर्यं नाशनं भवनाशनं परशुं दक्षिणे हस्ते वामे च दधतं धुनः रम्यं भृगुकुलोत्तंसं घनश्यामं मनोहरं शुद्धं बुद्धं महाप्रज्ञा पण्डितं रडपण्डितं रामं श्रीदत्तकरुणा भाजनं विप्ररञ्जनं मार्गडाशोषितान्ध्यंशं पावनं चिरजीविनं य एतानि जपेद्राम नामानि सकृती भवेत्। कराभ्यां परशुं चापं दधानं रेणुकात्मजं जामदग्न्यं भजे रामं। भार्गवं क्षत्रियान्तकम्। नमामि भार्गवं रामं रेणुकाचित्तनन्दनं। मोचितं वार्तिमुत्पात नाशनं क्षत्रनाशनं। भयार्तस्वजनत्राण तत्परं धर्मतत्परं। गतगर्वप्रियं शूरं जमदग्निसुतं मतं। वशीकृतमहादेवं दृप्तभूपकुलान्तकं। तेजस्विनं कार्तवीर्यं नाशनं भवनाशनं। परशुं दक्षिणे हस्ते वामे च दधतं धुनः। रम्यं भृगुकुलोत्तंसं घनश्यामं मनोहरं। शुद्धं बुद्धं महाप्रज्ञा पण्डितं रणपण्डितं। रामं श्रीदत्तकरुणा भाजनं विप्ररञ्जनं। मार्गडाशोषितान्ध्यंशं पावनं चिरजीविनं। य एतानि जपेद्राम नामानि सकृती भवेत्। इति श्री वासुदेवनन्दन सरस्वती विरचितं श्रीपरशुरामस्तोत्रं सम्पूर्णम्।